दशकम नाले अष्टांग योगम कल्यताम राकम कल्यतां मम कुरुष्वतावतीं कल्यते भवदुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टया शुदवतुष्टिमाप्नुयाम् ब्रह्मचर्यदृढदादिभिर्यमैः आप्लवादिनियमैश्च पाविताः कुर्महे दृढममीषु खासनं पङ्गजात्यमभिवा भवत्पराः तारमन्दरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्य आस्महे भवद् उपासनोन्मुखाः अस्फुटेव उषिते प्रयत्नतो धारयेम दिशनां मुहुर्मुहुः तेन भक्तिरसमन्दरार्द्रतामुद्वहेम भवदङ्क्रिचिन्तकाः विस्फुटावयव भेदसुन्दरं त्वत्त्वभूसुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरदास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीमुन्मिषन् मधुरदाहृदात्मनाम् सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते तत्समाद्वतन रूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिता पुनरतः परुच्युतौ आरभेमहि च धारणातिकम् इत्थमप्यसन निर्भरोल्लस त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरेम सुखनारदादिवत् त्वत्समाधिविजयेतु यः पुनः मङ्क्षुमोक्षरसिगक्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नय त्यज सुषुम्नयाशनैः लिङ्गदेहमभिसन्त्य जन्नतो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतु मूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलर्क्षपक्षकैः उत्तरायन जुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्तितोतमहरालये यदा शेषभक्त्रदहनोष्मणार्ध्यते ईयते भवदुभाश्रयस्तथा वेदसप्पदमदः पुरैव वा तत्र वा तव पदे तव वसन् प्राकृतप्रलययेति मुक्तता स्वेच्छया खलु पुराभिमुच्यते संविभित्य जगदण्डमोजसा तस्य चक्षिदि भयोमहो निलद्यो महत्प्रकृतिसप्तकावृतिः तप्तदात्मकतया विशन् सुखीयाति ते पदमनावृतं विभो अर्चिरादिगतिमीतृषीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयानुच्चरन्तमनिलेश पाहि माम् सर्वत्र गोविंद नाम संकीर्तनं गोविंद गोविंद गुरुवायूरप्पा चरणं